नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। सप्लैको संघस्य 20तम वार्षिक समारोह पश्चात्तले बह्व्यः नूतनपद्धत्यः उपार्पणानि च आविष्कृत्य सप्लैको संघः केरळराज्यस्य सर्वेषु 140 नियोजकमण्डलेषु सञ्चरन्ति महावणानि नवंबर मासस्य प्रथमदिनात् प्रभृति आरभत। रेशन कार्ड स्वामिनं प्रति 19,300 रूप्यकेभ्यः दीयमानस्य नालिकेरतैलस्य परिमाणं 1 लिटर्तः 2 लिटर् पर्यन्तं वर्धापितम्। ओणम् उत्सव पश्चात्तलेषु 25 रूप्यकेषु दीयमानस्य 20 किलोग्राम् तण्डुलस्य विक्रयस्य स्थिरत्वं च चकार। सहस्राधिकानां रूप्यकाणाम् उपरि वस्तूनि सम्पादयतां कृते 1 किलो शर्करा 5 रूप्यकेषु ददाति। बुभुक्षारहित केरलम् इति नाम आर्जितुं केरला सिविल सप्लाई संघः महान् यज्ञः योगदानं च करोति इति भक्ष्यमन्त्री श्री GR अनिल प्रस्तावयामास। धन्यवादः।